श्रीगरुडकवचम् हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम् हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम् हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः
स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप्-छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप्-छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्।
हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरु मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरु मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः
ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। श्रीगरुडकवचम्। हरिः ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप् श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरू मे पातु उरगिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलींस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। ॐ श्रीगरुडदण्डकम्। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। नमः पन्नगनत्थाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पादमन्दराय गरुत्मते गरुडमखिलवेदनीडादिरूढं द्विषत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृत स्कन्धमीडे स्वनीडागतिप्रीतरुद्रासु कीर्तिस्तनाभोगगाढोपगूढ स्फुरत्कण्टकव्रातवेधव्यथावेपमान द्विजिह्वाधिपाकल्पविस्फार्यमाण स्फटावाटिकारत्नरोचिच्छटाराजिनीराजितं कान्तिकल्लोलिनीराजितम् जय गरुड सुपर्ण दर्वीकराहार देवाधिपाहारहारिन् दिवौकस्पति क्षिप्तदम्भोळिधाराकिणाकल्पकल्पान्तवातूल कल्पोदयानल्पवीरायितोद्यच्चमत्कार दैत्यारिजैत्रध्वजारोह निर्धारितोत्कर्ष संकर्षणात्मन् गरुत्मन्मरुत्पञ्चकाधीश सत्यादिमूर्ते न कश्चित् समस्ते नमस्ते पुनस्ते नमः।
नम इदमहजत्स पर्याय पर्याय निर्यातपक्ष नीलास्फालनोद्वेलपाधोधि वीचीचपेटाहतागाध पातालभाङ्कार संक्रुद्धनागेन्द्रपीडा सृणीभावभास्वन्नखश्रेणये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रिणे दंष्ट्रयत्तुभ्यमध्यात्मविद्या विधेया विधेया भवद्दास्यमापादयेथा दयेथाश्च मे मनुरनुगतपक्षिवक्त्र स्फुरत्तारकस्तावकश्चित्रभानुप्रिय शेखरस्त्रायताम् न स्त्रिवर्गापवर्गप्रसूतिः परव्योमधामन् वलद्वेषितर्पज्वलद्वालखिल्यप्रतिज्ञावतीर्न स्थिरां तत्त्वबुद्धिं परां भक्तिदेनुं जगन्मूलकन्दे मुकुन्दे महानन्ददोग्ध्रिं दधीथा मुधा कामहीना महीना महीनान्तक षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथदण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम् विचित्रसिद्धिदः सोऽयं वेङ्कटेशविपश्चिता गरुडध्वजतोषाय गीता गरुडदण्डकः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। सहस्रादित्यसङ्काशं सहस्रवदनं प्रभुं सहस्रदं सहस्रारं प्रपद्येऽहं सुदर्शनम् हसन्तं हारकेयूर मुकुटाङ्गतभूषणैः शोभनैर्भूषिततनुं प्रपद्येऽहं सुदर्शनम् स्राकारसहितं मन्त्रं वदतां शत्रुनिग्रहं सर्वरोगप्रशमनं प्रपद्येऽहं सुदर्शनम् रणत्किङ्किणिजालेन राक्षसघ्नं महाद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनम् हूङ्कारभैरवं भीमं प्रणतार्तिहरं प्रभुं सर्वदुष्टप्रशमनं प्रपद्येऽहं सुदर्शनम् भट्सारान्तमनिर्देश्यं दिव्यमन्त्रेण संयुतं शुभं प्रसन्नवदनं प्रपद्येऽहं सुदर्शनम् एतैः षड्भिस्तुतो देव प्रसन्न श्रीसुदर्शनः रक्षां करोतु सर्वात्मा सर्वत्र विजयी भवेत्।
सुदर्शन महाज्वाल प्रसीद जगतः पते तेजोराशे प्रसीद त्वं कोटिसूर्यमितप्रभः अज्ञानतिमिरध्वंसिन् प्रसीद परमाद्भुतः सुदर्शन नमस्तेस्तु देवानां त्वं सुदर्शन असुराणां सुदुर्दर्श पिशाचानां भयङ्कर भिञ्जकाय नमस्तेस्तु सर्वेषामपि तेजसा शान्तानामपि शान्ताय घोराय च धुरात्मनां चक्राय चक्ररूपाय परचक्राय मायिने हतये हेतिरूपाय हेतीनां पतये नमः कालाय कालरूपाय कालचक्राय ते नमः उग्राय चोग्ररूपाय गृद्धोल्काय नमो नमः सहस्राराय शूराय सहस्राक्षाय ते नमः सहस्राक्षादिपूज्याय सहस्रारशिरसे नमः ज्योतिर्मण्डलरूपाय जगत्त्रितयधारिणे त्रिनेत्राय त्रयीधाम्ने नमस्तेस्तु त्रिरूपिणे त्वं यज्ञस्त्वं वषट्कार त्वं ब्रह्मा त्वं प्रजापतिः त्वमेव वह्निस्त्वं सूर्य त्वं वायुस्त्वं विशाम्पतिः आदिमध्यान्तशून्याय नाभिचक्राय ते नमः ज्ञानविज्ञानरूपाय ध्यानध्येयस्वरूपिणे चिदानन्दस्वरूपाय प्रकृते मृदघात्मने चराचराणां भूतानां सृष्टिस्थित्यन्तकारिणे सर्वेषामपि भूतानां त्वमेव परमागतिः त्वयैव सर्वं सर्वेश भासते सकलं जगत् त्वदीयेन प्रसादेन भास्करोऽस्मि सुदर्शन त्वत्तेजसां प्रभावेन मम तेजो हतं प्रभो भूयः संहार तेजस्त्वम् अविषह्यं सुरासुरैः त्वत्प्रसादादहं भूयः भविष्यामि प्रभान्वितः क्षमस्वते नमस्तेस्तु अपराधं कृतं मया भक्तवत्सल सर्वेश प्रणमामि पुनः पुनः इति स्तुतो भानुमता सुदर्शन
सहस्रभानौ कृपया प्रसन्नः। इति श्री कुम्भकोणमाहात्म्ये श्रीसूर्यकृत श्रीसुदर्शनस्तोत्रम्